शृणुवत्स प्रवक्ष्यामि अद्यास्तोत्रं महाफलम्। यः पठेत् सततं भक्त्या स एव विष्णुवल्लभः। मृत्युव्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे। अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि। द्वौ मासौ बन्धनान्मुक्तिर्विप्रक्रात् श्रुतं यदि। मृतवत्सा जीववत्सा षण्मासं श्रवणं यदि। नौकायं सङ्कटे युद्धे पठनाज्जयमाप्नुयात्। लिखित्वा स्थापयद् गेहे नाग्निचौरभयं क्वचित्। राजस्थाने जयी नित्यं प्रसन्नः सर्वदेवतः। ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला। इन्द्राणी अमरवत्यामम्बिका वरुणालये। यमालये कालरूपा कुबेरभवने शुभा। महानन्दाग्निकोणे च वायव्यां मृगवाहिनी। नैऋत्यं रक्तदन्ता च ऐशान्यां शूलधारिणी। पाताले वैष्णवीरूपा सिंहले देवमोहिनी। सुरसा च मणिदीपे लङ्कायं भद्रकालिका। रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे। विरजा ओड्रदेशे च कामाख्या नीलपर्वते। कालिका वङ्गदेशे च अयोध्यायं महेश्वरी। वर्णस्यावन्नपूर्णा गयाक्षेत्रे गैश्वरी। कुरुक्षेत्रे भद्रकाली व्रजे कात्यायनी परा। द्वारकायं महामायं मथुरायं महेश्वरी। क्षुधा त्वं सर्वभूतानां वेला त्वं सगरस्य च। नवमी शुक्लपक्षस्य कृष्णस्यैकादशी परा। दक्षस्य दुहिता देवी दक्षजग्विनाशिनी। रामस्य जानकी त्वं हि रावणध्वंसकारिणी। चण्डमुण्डमधे देवी रक्तबीजविनाशिनी। निशुम्भ शुम्भमथनी मधुकैटभघातिनी। विष्णुभक्तिप्रदा दुर्गा सुखदा मोक्षदा सदा। जया मे जाग्रतः पातु विजया पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गसिंहवाहिनी। शिवदूती उग्रचण्डा प्रत्यक्षे परमेश्वरी। विशालाक्षी महामाया कौमारी शङ्खिनी शिवा। चक्रिणी जयदात्री चरणमत्तारणप्रिया। दुर्गा जयन्ती काली च भद्रकाली महोदरी। नरसिंही च वराही सिद्धिदात्री सुखप्रदा। भयङ्करी महारौद्री महाभयविनाशिनी। इति ब्रह्मयामले ब्रह्मनारदसंवादे आद्यास्तोत्रं समाप्तम्। হে বৎস, মহাফলপ্রদ আদ্যাস্তোত্র বলিব, শ্রবণ করো। যে সর্বদা ভক্তিপূর্বক ইহা পাঠ করে সে বিষ্ণুর প্রিয় হয়। এই কলিযুগে তাহার মৃত্যু ও ব্যাধি ভয় থাকে না। অপুত্রা তিন পক্ষকাল ইহা শ্রবণ করিলে পুত্র লাভ করে। ব্রাহ্মণের মুখ হইতে 2 মাস শ্রবণ করিলে বন্ধন মুক্তি হয়। 6 মাস কাল শ্রবণ করিলে মৃতবৎসা নারী জীববৎসা হয়। ইহা পাঠ করিলে নৌকায় সংকটে ও যুদ্ধে জয়লাভ হয়। লিখিয়া গৃহে রাখিলে অগ্নি বা চোরের ভয় থাকে না। রাজস্থানে নিত্য জয়ী হয় এবং সর্বদেবতা সন্তুষ্ট হন। হে মাতঃ, তুমি ব্রহ্মলোকে ব্রহ্মাণী, বৈকুণ্ঠে সর্বমঙ্গলা, অমরাবতীতে ইন্দ্রাণী, বরুণালয়ে অম্বিকা, যমালয়ে কালরূপা, কুবের ভবনে শুভা, অগ্নিকোণে মহানন্দা, বায়ুকোণে মৃগবাহিনী, নৈঋত কোণে রক্তদন্তা, ঈশান কোণে শূলধারিণী, পাতালে বৈষ্ণবী রূপা, সিংহলে দেবমোহিনী, মণিদ্বীপে সুরসা, লঙ্কায় ভদ্রকালিকা, সেতুবন্ধে রামেশ্বরী, পুরুষোত্তমে বিমলা, উৎকলে বিরজা, নীলপর্বতে কামাখ্যা, বঙ্গদেশে কালিকা, অযোধ্যায় মহেশ্বরী, বারাণসীতে অন্নপূর্ণা, গয়াক্ষেত্রে গয়েশ্বরী, কুরুক্ষেত্রে ভদ্রকালী, ব্রজে শ্রেষ্ঠা কাত্যায়নী, দ্বারকায় মহামায়া, মথুরায় মাহেশ্বরী। তুমি সমস্ত জীবের ক্ষুধা স্বরূপা, সমুদ্রের বেলা।